स्ववृत्तिव्यासङ्गो नियतमथ मिथ्या प्रलपनम् कुतर्केष्वभ्यासः सततपरपैशून्यमननम् अपि श्रावं श्रावं मम तु पुनरेवं गुणगणा ऋते त्वत्को नाम क्षणमपि निरीक्षेत वदनम् विशालाभ्यामाभ्याम् किमिह नयनाभ्याम् खलु फलम् नयाभ्यामालीढा परमरमणीया तव तनुः अयम् हिन्यक्कारो जननि मनुजस्य श्रवणयोः ययोर्नान्तर्यातस्तव लहरिलीला कलकलः विमानैः स्वच्छन्दम् सुरपुरमयन्ते सुकृतिनः पतन्ति द्राक्पापा जननि नरकान्तः परवशाः विभागोऽयं तस्मिन् अशुभमयमूर्तौ जनपदे न यत्र त्वं लीलादलितमनुजाशीषकलुषा अपिघ्नन्तो विप्रान् अविरतमुशन्तो गुरुसतीः पिबन्तो मैरेयम् पुनरपि हरन्तश्च कनकम् विहाय त्वय्यन्ते तनुमतनुदानाध्वरजुषाम् उपर्यम्ब क्रीडन् अखिलसुरसम्भावितपदाः अलभ्यं सौरभ्यं हरति सततं यः सुमनसाम् क्षणादेव प्राणानपि विरहशस्त्रक्षतहृदाम् दीयानां लीला चलितलहरीणां व्यतिकरात् पुनीते सोऽपि द्राग् अहः पवमानस्त्रिभुवनम्